ॐ गणान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादानम् ॐ यज्ञेन यज्ञमयन्तदेवास्तानि धर्माणि प्रथमान्यासन् देहानाकं महिमानस्स चन्दयत्र पूर्वे साध्या सन्ति देवाः ॐ राजाधिराजाय साहिने नमो वयं वै श्रवणाय कुर्महे समे काम कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै वैश्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भौजं स्वाराज्यं वैराज्यं पारमेष्ट्यं राज्यं महाराजमाधिपत्यमयं समन्तपर्याये स्याथ सार्वभौमः सार्वायुष आन्तार्धात् परार्धात् पृथिव्यै समुद्रपर्यन्ताया एकरादिति तदप्येष श्लोको विगीतो मरुदपर्वेष्टारो मरुतस्या वसनगृहे आवेक्ष्य कामप्रे विश्वे देवा सभा सद इति